शिवलीला। मृकण्डुः भृगुवंशीयः महर्षिः। तस्य पत्नी मरुद्वती। बहुकालपर्यन्तं तयोः सन्तानप्राप्तिः न अभवत्। तदर्थं तौ व्रतपूजादिकं कृतवन्तौ। अनेकपुण्यक्षेत्रेषु तपः आचरितवन्तौ। एवं क्रमेण एकदा केदारक्षेत्रं गत्वा तत्र केदारेश्वरं सेवमानौ तत्रैव उषितवन्तौ। एवं हि सति एकस्मिन् दिने तौ मुनिदम्पती केदारेश्वरं पूजयित्वा ध्यानमग्नौ जातौ। तदा इदानीं भवतोः सेवया अलम्, स्वीयम् आश्रमं गच्छताम्, भवतोः पुत्रभाग्यं सिद्ध्यति इति काचित् अशरीरवाणी श्रुता। ध्यानसमये तां दिव्यवाणीं श्रुत्वा मृकण्डुदम्पती महता सन्तोषेण स्वीयं गृहं प्रत्यागतवन्तौ। गच्छता कालेन मरुद्वती गर्भिणी भूत्वा एकं पुत्रं प्रसूतवती। पुत्रस्य जननसमये आकाशतः एषः बालः अल्पायुः, तस्य आयुः केवलं 12 वर्षपरिमितम् इति अशरीरवाणी श्रुता। तां वाणीं श्रुत्वा तौ मुनिदम्पती आनन्दशिखरतः साक्षात् दुःखसागरे पतितवन्तौ। अत्यन्त दुःखितौ तौ अन्ते एतत् सर्वं शिवलीलाफलं, सः एव ददाति, पुनः सः एव एवं वदति, वयं किं वा कर्तुं शक्नुमः इति चिन्तयन्तौ यथा कथञ्चित् पुत्रस्य बाललीलां पश्यन्तौ समाधानं प्राप्तवन्तौ। मृकण्डुमहर्षिः यथाविधि पुत्रस्य जातकर्माणि समाप्य मार्कण्डेयः इति नामकरणं कृतवान्। मार्कण्डेयः प्रतिदिनं प्रवर्धमानः उपनयनसंस्कारानन्तरं गुरुकुलं गत्वा विद्याभ्यासं कुर्वन् 11 वर्षीयः भूत्वा जननीजनकयोः समीपम् आगतवान्। ब्रह्मतेजसा शोभमानं प्रियपुत्रं दृष्ट्वा तयोः हृदयकम्पनम् आरब्धम्। इदानीम् 1 वर्षम् एव अवशिष्टम् अस्ति। विद्यासम्पन्नं सुकुमारं दृष्ट्वा मरुद्वती सन्तोषं नैव प्राप्तवती। प्रत्युत तं समालिङ्ग्य अश्रुधारां स्रावितवती। तां दृष्ट्वा रोदनस्य कारणं किम् इति मार्कण्डेयस्य प्रश्नस्य उत्तरमपि तस्याः रोदनमेव। अन्ते मृकण्डुः एव यथा कथञ्चित् बहु कष्टेन मार्कण्डेयस्य अल्पायुषः विचारं तथा तस्य पूर्ववृत्तान्तं सर्वं कथितवान्। तं विचारं श्रुत्वा मार्कण्डेयः दुःखितः न अभवत्। दृढचित्तः सः कर्तव्यकर्म किम् इति किञ्चित् आलोच्य, चिन्ता मास्तु, भवतोः आशीः अस्तु, इदानीं तपः कृते अहं गच्छामि, शिवानुग्रहेण मृत्युं जित्वा चिरायुः भूत्वा एव प्रत्यागमिष्यामि इति उक्त्वा मातापितरौ नमस्कृतवान्। मृकण्डुः मरुद्वती च कुमारम् आलिङ्ग्य चिरञ्जीवी भवतु इति आशीर्वचनम् उक्तवन्तौ। तस्मिन् एव समये तत्र नारदः समागतः। मृकण्डुः नारदं सत्कृत्य कुमारस्य सर्वं वृत्तान्तं निवेदितवान्। नारदः मार्कण्डेयस्य दृढसङ्कल्पं दृष्ट्वा सम्प्रीतः भूत्वा, वत्स मार्कण्डेय, भवान् साक्षात् गौतमीतीरं गच्छतु, तत्र एकाग्रचित्तेन पञ्चाक्षरी मन्त्रं जपन् शिवार्चनं करोतु, भवतः इष्टं सिद्ध्यति इति आशीर्वचनसहितम् उक्त्वा निर्गतवान्। मार्कण्डेयः गौतमीतीरं गत्वा तत्र सैकतलिङ्गस्य प्रतिष्ठापनं कृत्वा, भो चन्द्रशेखर, भवान् एव रक्षकः, भवत्पादाश्रितं मां यमः किं वा कर्तुं शक्नुयात्, भवन्तं शरणम् आगतः अस्मि इति वदन् शिवध्यानपरः भूत्वा तपः कर्तुम् आरब्धवान्। तदा त्रिलोकसञ्चारी नारदः यमस्य समीपं गत्वा, पश्यतु भो यमराजा, मृत्युं निवारयितुं मार्कण्डेय नामकः मुनिबालः तपः आचरन् अस्ति। लोके इदानीं भवतः बलस्य परीक्षाकालः सन्निहितः इति विशेषवार्तां वदनिव उक्त्वा ततः निर्गतवान्।
मार्कण्डेयस्य आयुषः अन्तिमदिनं सन्निहितम्। यमः मार्कण्डेयस्य प्राणान् आनेतुं स्वीयदूतान् प्रेषितवान्। किन्तु ते यमकिङ्कराः मार्कण्डेयस्य समीपं गन्तुम् अपि असमर्थाः भूत्वा प्रतिनिवृत्य धावन्तः गत्वा यमस्य पुरतः अवनतमस्तकाः स्थितवन्तः। एतद् दृष्ट्वा स्वयं यमः एव दण्डपाशादिकं धृत्वा कृष्णवर्णीयं महिषम् आरुह्य मार्कण्डेयस्य समीपं गतवान्। यदा सः तत्र आगतः तदा मार्कण्डेयः शिवलिङ्गस्य उपरि मस्तकं संस्थाप्य द्वाभ्यामपि हस्ताभ्यां शिवलिङ्गं दृढम् आलिङ्ग्य ध्यानपरः आसीत्। तदा यमः स्वीयं कालपाशं मार्कण्डेयस्य कण्ठं प्रति क्षिप्तवान्। तेन पाशेन शिवलिङ्गं मार्कण्डेयस्य कण्ठः च युगपत् बद्धौ। उत्तरक्षणे शिवलिङ्गमध्यात् शिवः आविर्भूय प्रलयकालीन रुद्ररूपं धृत्वा तृतीयनेत्रम् उन्मील्य यममुद्दिश्य स्वीयं त्रिशूलम् उन्नीतवान्। तदा यमः भयेन कम्पमानः अञ्जलिबद्धः भूत्वा भो हर महादेव रक्षतु रक्षतु इति याचमानः अधः पतितवान्। शिवः मार्कण्डेयस्य शिरसः उपरि अभयहस्तं संस्थाप्य वत्सा भवतः मरणम् एव नास्ति, भवान् चिरञ्जीवी भविष्यति इति वरेण अनुगृहीतवान्। शिवस्य क्रोधं दृष्ट्वा भीताः सर्वाः देवताः तत्र समागत्य शिवं नमस्कृत्य यमं विना सर्वे लोकाः अव्यवस्थिताः भवन्ति, अतः यमं क्षाम्यतु इति प्रार्थितवन्तः। शिवस्य अनुग्रहेण यमः पुनर्जन्म प्राप्तवान् इव उत्थाय स्वीयं लोकं गतवान्। तस्मिन् दिने स्वीयपुत्रस्य अन्वेषणं कृतवन्तौ मृकण्डुः मरुद्वती च तत्र आगत्य शिवानुग्रहेण नूतनशोभायुक्तं स्वीयं पुत्रं दृष्ट्वा शिवलीलां श्लाघमानौ चिरञ्जीविना पुत्रेण सह स्वनिवासं गतवन्तौ। इत्थं यदा मार्कण्डेयः चिरायुः अभवत् तदा अन्येषाम् आयुः परिमाणस्य गणनार्थं विशेषज्ञानार्थं च अनेके तस्य समीपम् आगच्छन्ति स्म। इन्द्रद्युम्न नामकः महाराजः स्वजीवनकाले महतीं कीर्तिं सम्पाद्य बहुकालं यावत् स्वर्गसुखानि अनुभूतवान्। यदा तस्य यशः क्षीणं जातं तदा स्वर्गवासिनः इदानीं भूलोके भवतः नाम संकीर्तनं कोऽपि न करोति, अतः इतः परं भवतः स्वर्गवासस्य अवकाशः नास्ति, भूलोकं प्रतिगच्छतु इति उक्तवन्तः। इन्द्रद्युम्नः भूलोकं प्रत्यागत्य स्वनामधेयं कः स्मरति इति अन्वेषणं कुर्वन् मार्कण्डेयस्य समीपम् आगतवान्। अहं भवन्तं न जानामि, मदपेक्षया ज्येष्ठः प्रावारकर्णनामकः उलूकः अस्ति, तं पृच्छतु इत्युक्तवान् मार्कण्डेयः। द्वौ अपि प्रावारकर्णस्य समीपं गतवन्तौ। अहमपि भवन्तं न जानामि, किन्तु मत्तः अपि वृद्धतरः नालिकजङ्घ नामकः बकः अस्ति, तं पृच्छामः इति उक्त्वा प्रावारकर्णः अपि ताभ्यां सह प्रस्थितवान्। नालिकजङ्घस्य अपि इन्द्रद्युम्नस्य परिचयः न आसीत्। सः तैः सह स्वापेक्षया वृद्धतरस्य अकूपारनामकस्य कूर्मस्य समीपं गतवान्। अकूपारः इन्द्रद्युम्नं दृष्ट्वा अहो इन्द्रद्युम्न, अहं सर्वदा भवतः स्मरणं करोमि। एषः तटाकः भवत्कारणेन एव जातः। भवान् तु अनेक यागान् कृतवान् खलु? तेषु यागेषु गोदानसमये गवां पादाघातैः स्वयं जातः एषः तटाकः इत्युक्तवान्। इन्द्रद्युम्नस्य कीर्तिः इदानीमपि भूलोके अवशिष्टा अस्ति इति ज्ञात्वा देवदूताः पुनः तं स्वर्गं नीतवन्तः। भीमावतीनगरे शिवभक्तः कश्चित् सोमयाजी वसति स्म।
तस्य सिद्धरामनामकः एकः पुत्रः जातः। यदा सिद्धरामः 7 वर्षीयः जातः तदा सोमयाजी दिवङ्गतः। पितृविहीनं बालं माता एव महत्या प्रीत्या पालितवती। एवं हि सति दीपावली सन्निहिता। ततः पूर्वम् एकदा सिद्धरामः स्नेहितैः सह समिधादिकम् आनेतुम् अरण्यं गतवान्। तत्र सर्वे बालाः कस्यचित् वटवृक्षस्य अधोभागे उपविश्य परस्परं जल्पन्ति स्म। दीपावली कृते अस्माकम् अग्रजा आवुत्तः च आहूतौ। दीपावली दिने अस्माकं गृहे आपूपादि भक्ष्याणि कुर्वन्ति। अग्रजायै आवुत्ताय च नूतनवस्त्राणि यच्छन्ति। वयमपि खादामः इति बालाः महता उत्साहेन परस्परं वदन्ति स्म। तेषां वचनानि श्रुत्वा सिद्धरामः, वयमपि दीपावली कृते अग्रजाम् आवुत्तं च आह्वयामः। अस्माकं गृहे अपि पायसं करोति मम माता। अग्रजायै आवुत्ताय च नूतनवस्त्राणि दास्यामः इति उत्साहेन उक्तवान्। तस्य वचनानि श्रुत्वा बालाः उपहासं कुर्वन्तः, भवतः अग्रजा एव नास्ति, आवुत्तः कुतः आगच्छेत्? अस्माकं पुरतः असत्यं जल्पति वा? अस्तु, तर्हि वदतु, का भवतः अग्रजा? तस्याः नाम किम्? तस्याः गृहं कुत्र अस्ति? सा किं कार्यं करोति? किं पठितवती? तस्याः कति पुत्राः सन्ति? तेषां नामानि कानि? भवान् सर्वं जानाति वा? इति प्रश्नमालाम् एव सिद्धरामस्य उपरि क्षिप्तवन्तः। तेषां प्रश्नानां समाधानं वक्तुम् असमर्थः सिद्धरामः अवमानेन रोदनं कुर्वन् गृहम् आगतवान्। रुदन्तं पुत्रं दृष्ट्वा माता सम्भ्रमेण तं दृढम् आलिङ्ग्य, वत्सा, किं जातं? पतितवान् वा? अथवा कोऽपि ताडितवान् वा? किमर्थं रोदनं करोति? इति पृष्टवती। सिद्धरामः स्नेहितानां निन्दावाक्यानि मातरं कथितवान्। तस्य वचनं श्रुत्वा माता अवदत्, ते किमपि वदन्तु नाम, शृणोतु, अहं वदामि। भवतः अग्रजायाः नाम भ्रमराम्बा, भवतः आवुत्तः मल्लिकार्जुनः। तयोः गृहं श्रीशैलपर्वतस्य उपरि अस्ति। तयोः अष्टैश्वर्याणि अपि सन्ति। गणपतिः कुमारस्वामी च तयोः पुत्रौ। भवतः आवुत्तः सर्वेश्वरः। समस्तलोकः तस्य इच्छामनुसृत्य चलति। भवदीयः यः आवुत्तः अस्ति तस्य समानः आवुत्तः लोके कस्यापि नास्ति। ज्ञातं वा?